गरुडो भगवान् स्त्रोतस्तोभश्छन्दो मयः प्रभुः रक्षत्वशेष कृष्णेभ्यो विश्वक्सेनः स्वनामभिः। सर्वापद्भ्यो हरेर्नाम रूपयानायुधानिनः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षद भूषणा। यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवा। यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या दत्ते शक्ति स्वमायया। तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः। विदिक्षु दिक्षूर्ध्वमधः समन्ताद् अन्तः बहिर्भगवान् नारसिंह। प्रहापयल्लोकभयं स्वनेन स्वतेजसाग्रस्त समस्ततेजाः। मघवन्निदमाख्यातं वर्म नारायणात्मकं विजेष्यस्यञ्जसायेन दंशितोऽसुरयूथपाम्। एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा।